श्रीराम अष्टोत्तरशतनामवली ॐ श्रीरामाय नमः ॐ रामभद्राय नमः ॐ रामचन्द्राय नमः ॐ शाश्वताय नमः ॐ राजीवलोचनाय नमः ॐ श्रीमते नमः ॐ राजेन्द्राय नमः ॐ रघुपुङ्कवाय नमः ॐ जानकीवल्लभाय नमः ॐ जैत्राय नमः ॐ जिदामित्राय नमः ओं जनादनाय नम ओं नमः, नम ओं नमः, नम शरणत्राण शरण्त्राणसराय नमः, ओं वाली प्रमथनाय नमः, ओम वग्मिने नमः, ओम सत्यवाजे नमः, ओम सत्यविक्रमाये नमः, ओम सत्यव्रताय नमः, ओम व्रततराय नमः, ओम सता हनुमताश्रिताय नम ओम फोसलेय नमः ॐ घरद्वस्विने नमः ॐ विराधवतपण्डिताय नमः ॐ विभीषणपरित्राणाय नमः ॐ हरकोदण्डखण्डनाय नमः ॐ हरको सप्ततालप्रभेद्यै नमः ॐ दशग्रीवशिरोहराय नमः ॐ जामदत्यमहादर्पदळनाय नमः ॐ तातकाङ्कताय नमः ॐ वेदान्तसाराय नमः ॐ वेदात्मने नमः ॐ भवलोकास्य वेषजाय नमः ॐ त्रिमूर्तये नमः ॐ त्रिगुणात्मकाय नमः ॐ त्रिलोकात्मने नमः ॐ त्रिलोकरक्षकाय नमः ॐ धन्विन्ये नमः ॐ दण्डकारण्यवर्तनाय नमः ॐ अहल्याशापशमनाय नमः ॐ पितृभक्ताय नमः ॐ वरप्रताय नमः ॐ जितेन्द्रियाय नमः ॐ जितक्रोताय नमः ॐ जितमित्राय नमः ॐ जगद्गुरुवे नमः ॐ वृक्षवानरसङ्काते नमः ॐ चित्रकूटसमाश्रये नमः ॐ जयन्तत्राणवरधाय नमः ॐ सुमित्रापुत्रसेविताय नमः ॐ सर्वदेवाद्देवाय नमः ॐ मृतवानरजीवनाय नमः ॐ प्रे नमः ॐ महादेवाय नमः ॐ महाभुजाय नमः ॐ सर्वदेवस्तुताय नमः ॐ सौम्याय नमः ॐ ब्रह्मण्याय नमः ॐ मुनिसंस्तुताय नमः ॐ महायोगिने नमः ॐ महोदराय नमः ॐ सुग्रीवेप्सितराजदाय नमः ॐ सर्वभुम्यादेकफलिने नमः ॐ स्मृतस्वरोगनाशनाय नमः ॐ आदिपुरुषाय नमः ॐ परमपुरुषाय नमः ॐ महापुरुषाय नमः ॐ पुण्योदयाय नमः ॐ दयासाराय नमः ॐ पुरुषोत्तमाय नमः ॐ स्मितवत्प्रताय नमः ॐ अमितभाषिणे नमः ॐ पूर्वभाषिणे नमः ॐ राघवाय नमः ॐ अनन्तगुणगम्भीराय नमः ॐ धीरोधात्तगुणोत्तमाय नमः ॐ मयामानुषचारित्राय नमः ॐ महादेवादिपूजिताय नमः ॐ सेतुकृते नमः ॐ जितवाराशिये नमः ॐ सर्वतीर्थमयाय नमः ॐ हरये नमः ॐ श्यामाङ्गाय नमः ॐ सुन्दराय नमः ॐ शूराय नमः ॐ पीतवासने नमः ॐ धनुर्धराय नमः ॐ सर्वयज्ञादीपाय नमः ॐ यज्विने नमः ॐ जरामरणवर्णदाय नमः ॐ विपेषणप्रतिष्ठात्रे नमः ॐ सर्वगुणवर्णदाय नमः ॐ परमात्मने नमः ॐ परस्मै ब्रह्मणे नमः ॐ सच्चिदानन्दाय नमः ॐ परस्मै ज्योतिषे नमः ॐ परस्मै धाम्ने नमः ॐ पराकाशाय नमः ॐ पराल्सराय नमः ॐ परेशाय नमः ॐ पाराय नमः ॐ सर्वदेवत्मगाय नमः ॐ परस्मै नमः